Om Namah Shivaya. Maha Shivaratri wishes and prayers on behalf of all of us to Bhagavan Shiva to bless us with the commitment for the highest of the goal and the required sadhana. Please recognize the 11 personalities like 11 Rudras of Lord Shiva, the personality of inspiration, personality of hard work, the personality, Vyaktitva of Sadhaka, Shrota, Jignasu, Mumukshu, Shishya, Bhakta, Viragi, Lokasevaka, Dharma Samsthavaka. Similarly, as we do every day, let us remember Parabrahma Tattva, requesting him to reveal the truth to us. Let us pray to Lord Parameshwara Jagadishwara to remove the curtain of delusion, ignorance. Let us pray to all the Devata Ganas seated in our personality layers inside and outside to bless us with all the required Shaktis to do the sadhana and the Divya Daiva Seva. Let us remember the Guru Tattva, the Guru Parampara, Swaguru and our Acharyas. May they guide us continuously. May we receive it, use it. Let us remember Shruti Smriti Purana Itihasa Rupa Shruti Mata and commit for the study and pray for her blessings. Friends, today being Mahashivaratri day, we will do Rudra part of 15-20 minutes. Then we go for our Upanishad Adhyayana. Om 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 Sahanavavatu Sahanau Bhunaktu Sahaviryankaravavahai Tejasvinavadhitamastu Ma Vidvishavahai. Om Shanti Shanti Shanti. Om Namastaraya Namah Shambhave Chamayo Bhave Cha Namah Shankaraya Chamayaskaraya Cha Namah Shivaya Cha Shivataraya Cha. Om Namo Brahmadibhyo Brahma Vidya Sampradaya Kartrubhyo Vamsharashibhyo Mahadbhyo Namo Gurubhyaha. Om Nidhaye Sarva Vidyanam Vishaje Bhavaroginam Gurave Sarva Lokanam Dakshinamurtaye Namaha. Om Shankaram Shankaracharyam Keshavam Badarayanam Sutra Bhashya Krutau Vande Bhagavantau Punah Punah. Om Jairime Guruvehi Purvam Badavakya Pramanatah Vyakyatah Sarva Vedantaha Tan Nityam Pranatosmyaham. Om Shruti Smriti Purana Namalayam Karunalayan Namami Bhagavatpada Shankaram Loka Shankaram. Om Bhavata Janata Suhita Bhavita Nijaboda Vicharana Charumate Kalayeshwara Jiva Viveka Vidam Bhava Shankara Deshika Me Sharanam Bhavayeva Bhavaniti Me Nitaram Samajayata Chetasi Kautukita Mama Varaya Moha Mahajaladhim Bhava Shankara Deshika Me Sharanam. Om Brahmanandam Paramasukadam Kevalam Jnanamurtim Dvandvadaitam Gaganasadusham Tattvamasyadiraksham Ekam Nityam Vimalamachalam Sarvadhi Sakshibhutam Bhavatitam Trigunarahitam Sadgurum Tam Namami Parabrahmane Shruti Matre Samastam Brahma Vidya Acharyebhyo Rishibhyo Munibhyo Gurubhyo Devatabhyo Asmat Gurubhyo Namaha. श्री श्वेताश्वतर उपनिषद आचार्येभ्यो नमः. श्री दक्षिणामूर्ति परमात्मने नमः. सांब सदाशिवाय नमः. तेषां सर्वेषां कृपानुग्रहेण उपनिषदुक्त ब्रह्मात्मैक्य बोध सिद्ध्यर्थं श्रुति स्मृति पुराणे इतिहासोक्त
भगवद्भागवत ऋषिमुनि गुरुदेवता दर्शन अनुग्रह अनुभव प्राप्त्यर्थम सनातन धर्म से वैदिक हैंदव संस्कृते सांप्रदायानां शास्त्राणां भक्ति योग वेदांतादि मोक्ष प्रक्रियाणां पुनरुत्थान जागरण विश्वव्याप्ति विश्व आध्यात्मिक प्रगति शांति एकता पुरोभिवृद्ध्यर्थम अस्माकं सह अस्मिन् धर्म संस्थापने ये कंकणबद्धाः निष्ठिताः गुरवः आचार्याः आश्रमाः संस्थाः श्रेयोभिलाषिणः भक्ताः शिष्याः साधकाः सेवकाः तेषां सर्वेषां पूर्णायुरारोग्यैश्वर्यक्षेमस्थैर्यधैर्यादि समस्तशक्तिसम्पदा सानुकूल्यता साधनानां प्राप्ति बाह्य अभ्यंतर शत्रुविघ्न निर्मूलन द्वारा धर्म संस्थापन कार्य निरंतर दिग्विजयार्थम अस्यां महाशिवरात्र्यां शुभतिथौ अनेकानेक शास्त्राणाम् अध्ययन साधना मध्ये शिवानुग्रहेण मोक्ष प्राप्त्यर्थम श्री रुद्र नमक चमक पाठस्य लघुन्यास पूर्वक पारायणम श्री कृष्ण यजुर्वेदीय श्वेताश्वतरोपनिषदः श्री आद्यशंकर भाष्य समेत अध्ययनम साधना प्रयत्नं मोक्षार्थम वयं सर्वे करिष्यामहे. Sankalpa is done. While this is being chanted, Rudra Namaka Chamaka, 20 minutes it will take. Just feel the Lord is in your own heart, or feel the temple in your own town, or feel your presence in your own puja room, or any of the great Jyotirlingas, or even Bhagwan Shri Kailashji. Anywhere, reach there if possible, everywhere, mentally, and just feel the Abhishekam is done. Then Bhagwan is applied with Vibhuti, Chandana, Kunkuma, Pushpamala, and Bilvamala, and all. Also, Ashtotram, Arati. All Naivedyam and Arati. Today we will do chanting Naivedya Arati. You can, while the chanting is done, can try for that type of meditation. Let us see. Mahashivaratri is the best of the day of the entire year for all sadhakas, especially those who are studying the Vedanta Dhenam. Shiva Upasana is always of great help. Let us start. Om Adashri Rudra Prashnaha Laghunyasaha Om Om Namo Bhagavate Rudraya Om Om Athatmanam Shivatmanam Shri Rudra Rupam Dhyayet Shuddhaspadiga Sankasham Trinetram Panchavaktrakam Gangadharam Dashabhujam Sarva Varnabhushidam Neelagrivam Shashankangam Nagayagnopavitinam व्याघ्रचर्मोत्तरीयं च वरेण्यमभयप्रदं कमण्डलवक्षसूत्राणां धारिणं शूलपाणिनं ज्वलन्तं पिङ्गलजटाशिखामुद्योतधारिणं वृषस्कन्दसमारूढम् उमादेहार्धधारिणम् अमृतेनावृतं शान्तं दिव्यभोगसमन्वितं दिग्देवतासमायुक्तं सुरासुरनमस्कृतं नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययम् सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणम् एवं ध्यात्वा द्विजः सम्यक् ततो यजनमारभेद अथातो रुद्रस्नानार्चनाभिषेकविधिं व्याख्यास्यामः आदित्यैव तीर्थे स्नात्वा उदेत्य शुचिप्रयतो ब्रह्मचारी शुक्लवासात् देवाभिमुखस्थित्वा आत्मनि देवताः स्थापयेत् प्रजनने ब्रह्मा तिष्ठतु पादयोर्विष्णुस्तिष्ठतु हस्तयोर्हरस्तिष्ठतु बाहोरिन्द्रस्तिष्ठतु हृदये शिवस्तिष्ठतु कंठे वसवस्तिष्ठन्तु वक्त्रे सरस्वती तिष्ठतु नासिकयोर्वायुस्तिष्ठतु नयनयोश्चन्द्रादित्यौ तिष्ठेतां कर्णयोरश्विनौ तिष्ठेतां ललाटे रुद्रास्तिष्ठन्तु मूर्ध्न्यादित्यास्तिष्ठन्तु शिरसि महादेवस्तिष्ठतु शिखायां वामदेवस्तिष्ठतु पृष्ठे पिनाकी तिष्ठतु पुरतः शूली तिष्ठतु पार्श्वयो शिवाशङ्करौ तिष्ठेतां सर्वतो वायुस्तिष्ठतु ततो बहिः सर्वतोऽग्निर्ज्वालामाला परिवृतस्तिष्ठतु सर्वेष्वङ्गेषु सर्वा देवता यथा स्थानं तिष्ठन्तु मां रक्षन्तु ॐ अग्निर्मे वाचिश्रितः वाग्धृतये हृदयं मयि अहममृते अमृतं ब्रह्मणि वायुर्मे प्राणे श्रितः प्राणो हृदये हृदयं मयि अहममृते
अमृतं ब्रह्मणि सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि श्रितः मनो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे श्रिताः श्रोत्रगं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आपो मे रेतसि श्रिताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पृथिवी मे शरीरे श्रिताः शरीरगं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ओषधिवनस्पतयो मे लोमसुश्रिताः लोमानि हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि इन्द्रो मे बले श्रितः बलगं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पर्जन्यो मे मूर्ध्नि श्रितः मूर्धा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ईशानो मे मन्यौ श्रितः मन्युर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आत्मा मम आत्मनि श्रितः आत्मा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पुनर्म आत्मा पुनरायुरागात् पुनः प्राणः पुनराकूतमागात् वैश्वानरो रश्मिभिर्वावृधानः अन्तस्तिष्ठत्वमृतस्य गोपाः ओमस्य श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोर ऋषिः अनुष्टुप् छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्य परमपुरुषस्य एष रुद्रो देवता नमः शिवायेति बीजं शिवतरायेति शक्तिः महादेवायेति कीलकं श्रीसाम्ब सदाशिवप्रसादसिद्ध्यर्थे जपे विनियोगः ओम अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः दर्शपूर्णमासात्मने तर्जनीभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः निरुडपशुबन्धात्मने अनामिकाभ्यां नमः ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः सर्वकृत्वात्मने करतलकरपुष्टाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा चास्तुर्मास्यात्मने शिखायै वषड निरुडपशुबन्धात्मने कवचाय हुम् ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषट सर्वकृत्वात्मने अस्त्राय वड भूर्भुवस्वरोमेति दिग्बन्धः ध्यानम् ॐ आपातालनमस्तलान्तभुवन ब्रह्माण्डमाविस्फुरतः ज्योतिस्फाटिकलिङ्गमौलिविलसत् पूर्णेन्दुवान्तामृतैः हस्तोकाप्लुतमेकमीशमनिशं रुद्रानुवाकान् जपन् ध्याये दीप्सितसिद्धये द्रुपदं विप्रो विषिञ्चेत् शिवम् ब्रह्माण्डव्याप्तदेहावसितमरुचा भासमाना भुजङ्गैः कण्ठे कालाः कपर्दाः शशिकलाश्चण्डकोदण्डहस्ताः त्र्यक्षा रुद्राक्षमालाः प्रकटितविभवा शाम्भवा मूर्तिमेधाः रुद्रा श्रीरुद्रसूक्तप्रकटितविभवा न प्रयच्छन्तु सौख्यम् ॐ गणानान्त्वा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिस्सीदसादरम् ॐ श्रीमहागणपतये नमः ॐ शञ्च मे मयश्च मे प्रियञ्च मेऽनुकामश्च मे कामश्च मे सौ मनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे अन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे सीरञ्च मे लयश्च मरुतञ्च मे अमृतञ्च मे अयक्ष्मञ्च मे अनामयच्च मे जीवातुश्च मे दीर्घायुत्तं च मे अनमित्रञ्च मे अभयञ्च मे सुखञ्च मे शयनञ्च मे सुषा च मे सुहृदञ्च मे ओम शांति शांति शांतिः. Lagunyasa we have done. Now Rudra part Namaka Chamaka as said. Yes, remember Bhagavan Kailash ji, Bhagavan Pashupati ji, the 12 Jyotirlingas, Saurashtra, Somanatham, Seychelles, Mallikarjunam, Ujjainyam, Mahakalam, Omkaram, Amareshwaram, Paralyam, Vaidyanathan, Dhakinyam, Bhimashankaram, Setuvandithu Rameshan, Nageshan, Dharukavane, वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमेतटे हिमालये तु केदारं घुष्मेशं तु शिवालये तानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन्नरः सप्तजन्मकृतं पापं स्मरणेन नश्यति. So to all other Shiva mandiras which we have seen, including our own Puja Mandira, and finally in our own Hridaya, there is Shuddha Spatika Rupa, Lord Shiva. To him we are doing Abhisheka, asking him to reveal that essential nature to us. Let us do the
पारायणम्। ॐ अथ श्रीरुद्रप्रश्नः। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उदोतैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। या तैषु शिवतमा शिवं बभूवते धनुः। शिवा शरव्या या तव तया नो रुद्रमृडया। या ते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तनुवा शन्तमया गिरिशन्ताभिचाकशैः। या विशुं गिरिशन्धहस्ते बिभर्षस्तवे। शिवाङ्गिरित्रदां कुरु माहिगंसीः पुरुषं जगत्। शिवेन वचसा त्वा गिरिशाच्चावदामसि। यथा न सर्वमिज्जगदयक्ष्मकं सुमना असत्। अद्य वोचदधिवक्ताः प्रथमो दैव्योऽभिषग। अहीकृष्ट सर्वान् जम्बयन् सर्वा आश्चयातु धान्यः। असौ यस्ताम्रो अरुणौ तमभृसु मङ्गलः। ये चेमागन् रुद्राविदो दिक्षु श्रिता सहस्रशो वैशाखं हीडयीमहे। असव्यो वसर्पति नीलग्रीवो विलोहितः। उतैनं गोपादुषन्नदुषन्नुदहार्यः। उतैनं विश्वाभूतानि सदुष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे। अतो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च तन्वनस्त्वमुभयोरार्तयोर्ज्यां। याश्च ते हस्तैषवः पराता भगवो वपा। अवतत्यदनुस्त्वगं सहस्राक्षशते सुदे। निशीर्य शल्यानां मुखा शिवो न सुमना भव। विज्यन्दनुः कपर्दिनो विशल्यो बाणवागम् उद। अनेशन्नस्येषव आपुरस्य निषङ्गतिः। या ते हेतिर्मीडुष्टमहस्ते बभूव ते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। नमस्ते अस्त्वायुधाय नाथताय दुष्णवे। उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो इति रत्मानुडक्तु विश्वतः। अतो यैषुधिस्तवारे अस्मन्निदेहितं शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्यदिशाञ्जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय श्रीमते पतीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेते जगतां पतये नमो नमो रुद्राय तदाविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्तवतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणियाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमो उच्चैर्घोषायाक्रन्दयते पत्तीनां पतये नमो नमः कृष्णवीदाय धावते सत्त्वनां पतये नमः। नमः सहमानाय निव्याधिनां व्याधिनीनां पतये नमो नमः ककुवाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिणे श्रीमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सुखाभिभ्यो चिगागं सद्भ्यो मुष्टदां पतये नमो नमो शिवद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुरुञ्जानां पतये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विशुद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः सपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः। नमः व्याधिनेभ्यो विविद्यन्तेभ्यश्च वो नमो नमः गुणाभ्यस्तृगम्मतेभ्यश्च वो नमो नमः घृत्सेभ्यो घृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनानीभ्यश्च वो नमो नमः शत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नमो ईशुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वप्रतिभ्यश्च वो नमः। नमो भवाय च रुद्राय च नमः शर्वाय च पशुपते च नमः उग्राय च भीमाय च
पशुपते च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कवर्धिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च विविष्टाय च नमो मीडुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो भ्रते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे च अजिराय च नमः शीघ्राय च शीभ्याय च नमः ऊर्म्याय च अवस्वन्याय च नमः श्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च भगल्भाय च नमो जगन्याय च मुद्र्याय च नमः सौभ्याय च परिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च अश्रुताय च नमः शूराय च विन्दते च नमो वर्मणे च वरोधिने च नमो बिल्बिने च कौचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दुष्णवे च प्रमुषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषु धिपते च नमः तीक्ष्णेशवे च आयुधने च नमः स्वायुधाय च सुधन्वने च नमः स्तुत्याय च भत्याय च नमः काट्याय च नीप्याय च नमः शूद्याय च सरस्याय च नमो नाद्याय च वैशन्दाय च नमः कोप्याय च वट्याय च नमो वर्षाय च नमो मेघ्याय च विद्युत्याय च नमो इन्द्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च ओम हर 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 नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शंगाय च पशुपते च नमो उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो अन्ध्रे च हनीयसे च नमो वृक्षेभ्यो ऋकेशेभ्यो नमस्ताराय नमः शंभवे च वयोभवे च नमः शंकराय च वयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कुल्याय च नमः पार्याय च अवार्याय च नमः प्रथरणाय च उत्तरणाय च नमः तार्याय च लाद्याय च नमः षष्प्याय च वेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः हिरण्याय च प्रबध्याय च नमः किं शिलाय च क्षेणाय च नमः कवर्धिने च वलस्ते च नमो घोष्ट्याय च गृह्याय च नमः स्थल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः भागं सव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नमो उर्व्याय च सूर्व्याय च नमः पर्ण्याय च पर्णशद्याय च नमोपगुरमाणाय च अभिज्ञते च नमः आक्किदते च प्रक्किदते च नमो किरिकेभ्यो देवानागमदेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिरतेभ्यो नमः आमिवत्केभ्यः द्रापे अन्धसस्पदे दरिद्रनीललोहितः येषां पुरुषाणाम् येषां पशूनां माभिर्मारो वो येषां किञ्चनामवत् या ते रुद्रशिवा तनो शिवा विश्वाहवेशजी शिवा रुद्रस्य वेशजी तया नो मृड जीवसे इमाकं रुद्राय तवसे कवर्तिने क्षेत्वीराय प्रभरामहे मतिं यदा न शमसद्युपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनो मयस्कृति क्षेत्वीराय नमसा विधेमते यच्चं च योश्च मनुराय जे विधात दशाम तव रुद्रप्रणीतौ मानो महान्तमतमानो अर्भकमानो क्षन्तमतमानो क्षितं मानो वदी पितरम्मोत मातरं प्रियामानस्तनुवो रुद्ररीर्षः मानस्तोकेतने हेमान आयुष्मानो गोषुमानो अश्वेषुरीर्षः वीरान्मानो रुद्रमामितो अतिशविष्मन्तो नमसा विधेमते आरात्ते गोघ्नौतपूरुषयज्ञे क्षेद्वीराय सुम्नमस्मेदे अस्तु रक्षा च नोदि च देवपुरीदा च नः शर्म यच्छति वर्हाः स्तुहि श्रुतङ्गर्थसदं युवानं मृगन्न भीममुपात्तुमुग्रं मृडाचरित्रे रुद्रस्तवान्नो अन्यन्ते अस्मिन्योपन्धुसेनाः परिणो रुद्रसेतरुणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरा मगवद्भस्तनश्वमीड्वस्तोका यदनयाय मृडया मीडुष्टमशिवतमः शिवो न सुमना भव परमे वृक्षाय धन्निधाय कृत्तिं वसानाचरविनाकं बिभ्रदागहि विकृतविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगमयेत योन्यमस्मन्योपन्तुताः सहस्राणि सहस्रदा बाहोस्तव हेतयः तासामीशानो भगवत्पराची नामुखाकृति सहस्राणि सहस्रशो ये रुद्रादिभूम्याम् तेषाकं सहस्रयोजने वदन्वानि जन्मसि अस्मिन् महत्यर्णवे अन्तरिक्षे भवाधि नीलग्रीवाशितकण्ठा शर्वादः क्षमाचराः नीलग्रीवाशितकण्ठादेवमुद्राः पश्यताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्कवर्धिनः ये अन्येषु विद्यन्ति पात्रेषु विवतो जनान् ये पदाम्बुधिरक्षैलबृदाय विदः ये तीर्थानि प्रचरन्ति सुखावन्तो निषङ्गिणः ये एतावन्तश्च भूयागं सश्रुतिशो रुद्रावितस्थिरे तेषाकं सहस्रयोजने वदन्वानि जन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे दिवि शावन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचीर् दश दक्षिणा दश प्रतीचैर्दशोदीचैर्दशोर्ध्वास्तेभ्यो नमस्ते नमुडेन्दतेयं दिष्मश्च नोद्वेष्टितं भोजं मे ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्
उर्वारुकमिव बन्धनान् मृत्योर्मुक्षयमामृतात् यो रुद्रो अग्नव्यो अप्सुयोषधीशयो रुद्रो विश्वाभो नाविवेश तस्मै रुद्राय नमोऽस्तु तमुष्टु यस्तिष सुधन्वायो विश्वस्य क्षेतिवेशस्य यक्ष्वामहेसौ मनसाय रुद्रं नमो वीर्देववसनं दिवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे एष जोयगं शिवाभिमर्शनः एते सहस्रमयि तम्बाशा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य माया सर्वान् वेजामहे मृत्यवे स्वाहा ओं नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरस्य रुद्रमा विशान्तकः तेनान्येनाप्यायस्व सदा शिवोम ओम शान्ति शान्ति शान्तिः. That was Rudra Namakam, now Rudra Chamakam. Om Atha Chamaka Prashnah. ओम अग्ना विष्णु सचोष हेमावर्धन्तु वांगिरः द्युम्नैर्वाजे विरागदं वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसदिश्च मे दीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च मे आदितञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मौजश्च मे सहस्रमायुश्च मे जरा च महात्मा च मे तनुश्च मे सर्व च मे वर्व च मे अंगानि च मे अस्तानि च मे परोगंसि च मे शरीराणि च मे ज्येष्ठञ्च मादिवत्यञ्च मे मन्युश्च मे भामश्च मे वश्च मे हिमश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्रागुया च मे वृद्धञ्च मे वृद्धिश्च मे सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे वशश्च मे तिशिश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिष्यमाणञ्च मे सूक्तञ्च मे सुकृतञ्च मे वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुखञ्च मे सुभतञ्च वरुद्धञ्च वरुद्धिश्च मे क्लुप्तञ्च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे शंच मे मयश्च मे प्रियंच मे नुकामश्च मे कामश्च मे सौमनसश्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे अन्दाच मे दत्ता च मे क्षेमश्च मे दुतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे सीरञ्च मे लयश्च मृतञ्च मे अमृतञ्च मे अयक्ष्मञ्च मे अनामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे अनवित्रञ्च मे अभयञ्च मे सुखञ्च मे शयनञ्च मे सुषा च मे सुदिनञ्च मे ऊर्च मे सोनृदा च मे वयश्च मे रसश्च मे घृतञ्च मे मधुच मे शक्तिश्च मे सवीदिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रञ्च मे उद्भिद्यञ्च मे रयिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे बहुच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे क्षितिश्च मे कुयवाश्च मे नञ्च मे क्षुश्च मे बृहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे कल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामकाश्च मे अश्मा च मे मृत्तिका च मे गिरयश्च मे वरदाश्च मे स्कदाश्च मे वनस्पतेश्च मे हिरण्यञ्च मे अयश्च मे शेषञ्च मे त्रपुश्च मे श्यामं मे लोहञ्च मे अग्निश्च मापश्च मे रुदश्च मौषधयश्च मे कृष्णवच्चञ्च मे अकृष्णवच्चञ्च मे ग्राम्याश्च मे वशव आरण्याश्च यज्ञेन कल्बन्धां वित्तञ्च मे वित्तिश्च मे भूतिश्च मे वसुच मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे यमश्च मे इतिश्च मे गतिश्च मे अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूषा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे त्वष्टा च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे विष्णुश्च मे इन्द्रश्च मे शिरो च मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथ्वी च मे इन्द्रश्च मे अन्तरिक्षं च मे इन्द्रश्च मे द्यौश्च मे इन्द्रश्च मे विदेशश्च मे इन्द्रश्च मे मूर्धा च इन्द्रश्च मे प्रजापतिश्च मे इन्द्रश्च मे अगंशुश्च मे रश्मिश्च मे दाभ्यश्च मे पदिश्च मे पागंशुश्च मे अन्तर्यामश्च मे ऐन्द्रवायवश्च मे मैत्रा वरुणश्च मे अश्विनश्च मे प्रस्थानश्च मे शुक्रश्च मे मन्थि च महाग्रेणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे ऋतुग्राश्च मे तिग्राहयाश्च मे इन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च मे आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्निवदश्च मे आर्योजनश्च मे इध्वश्च मे बर्हिश्च मे वेदिश्च मे धिष्ण्याश्च मे शुचश्च मे शमसाश्च मे ग्रावाणश्च मे स्वरवश्च उपर्वाश्च मे दिशवणे च मे द्रोणकलशश्च मे वायव्यानि च मे पूतवृच्च माधवनीयश्च माग्निद्रञ्च मे विरदानञ्च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे प्रजाश्च मे अवभृदश्च मे स्वगाकारश्च मे अग्निश्च मे गर्भश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथ्वी च मे दिश्च मे दिश्च मे देवश्च मे शक्वरीरङ्गुलयोदिश्च मे यज्ञेन कल्पन्ता मृक्ष मे सामच मे स्तोमश्च मे यजुश्च मे दीक्षाश्च मे तवश्च मृदुश्च मे तपश्च मरुदुश्च मे व्रतञ्च मे होरात्रयोर्वृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेताम्
गर्भाष्टमे वत्साष्टमे त्रविष्टमे त्रवीचमे द्वितीयवार्षमे द्वितीयवीचमे पंचाविष्टमे पंचावीचमे त्रिवत्सष्टमे त्रिवत्साष्टमे तुर्यवार्षमे तुर्यवीचमे पष्टवार्षमे पष्टवीच मोक्षाष्टमे वशाष्टमे ऋषभष्टमे वेहंचमे अड्वांचमे धेनुष्टमायुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पताम पानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एकाच मे तिस्रश्च मे पंचच मे सप्तच मे नवच मे एकादश च मे त्रयोदश मे नव पंचदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पंचविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे चतुस्रश्च मे अष्टौ मे द्वादशश्च मे षोडश मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे षट्त्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे वाजश्च प्रसवश्चापिजश्च क्रतुश्च सुवश्च मूर्धश्च व्यस्नि मूर्धा च व्यस्नियश्चान्त्यायनश्चान्तस्य भौवनश्च भुवनश्चाधिपतिश्च अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्चापिजश्च क्रतुश्च सुवश्च मूर्धा च व्यस्नियश्चान्त्यायनश्चान्त्यश्च भौवनश्च भुवनश्चाधिपतिश्च ओम इडादेव होर्मनुर्यज्ञनेर्बृहस्पतिरुक्ता मदानिशं शिष्यस्तिष्वे देवाः सूक्तवाच पृथ्वीमातर्मामाहिकं सेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुदेन देवेभ्यो वाचमुद्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तम्मा देवावन्तु शोभायै पितरोन्वदन्तु शान्तिः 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 ओम निद्रपदे नमः निद्रपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शर्वाय नमः शर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः जलाय नमः जललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत् सोमस्य सूर्यस्य सर्वलिङ्गग्रस्तामिति पवित्रं सद्यो जातं प्रपद्यामि सद्यो जातवाय नमो नमः भवे भवेनाति भवे भवस्मां भवद्भवाय नमः वामदेवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलविकरणाय नमः बलविकरणाय नमः बलाय नमः बलप्रमदनाय नमः सर्वभूतमनाय नमः मनोन्मनाय नमः घोरेभ्यो थघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्क्षाग्मे महादेवाय तन्नो रुद्र प्रचोदयात् ईशान सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मा शिवो सदाशिवोम् ओम नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपते अंबिकापते उमापते पशुपतये नमो नमः ओम भवाय देवाय नमः शर्वाय देवाय नमः ईशानाय देवाय नमः पशुपतेय देवाय नमः रुद्राय देवाय नमः उग्राय देवाय नमः भीमाय देवाय नमः महते देवाय नमः श्री महादेवाय नमः ओम भवस्य देवसपत्ये नमः सर्वस्य देवसपत्ये नमः ईशानस्य देवसपत्ये नमः पशुपतेय देवसपत्ये नमः ओम रुद्रस्य देवसपत्ये नमः उग्रस्य देवसपत्ये नमः भीमस्य देवसपत्ये नमः महतो देवसपत्ये नमः ओम श्री सांब सदाशिवाय नमः धूपदीपान् समर्पयामि नैवेद्यं निवेदयामि ओम भूर्भुवस्सुप्राणाय पानमध्ये मध्ये मंगलनीराजनं दर्शयामि ओम न तत्र सूर्यो भाति न चन्द्रतारकं नेमा विद्युतो भान्ति कुतोऽयमग्निः तमेव भाति गुरुभ्यो कात्यायनाय विद्महे कन्याकुमारी ओम श्री सांब शास्त्र की जय गुरुमय सनातन धर्म की जय वैदिक हिंदू संस्कृति की जय अध्यात्म की विधार की जय पार्वती पदे हर हर महादेव हर ओम नमः शिवाय just chant 18 times om namah shivaya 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 ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय
Om Namah Shivaya. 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 Let us do our Upanishad Adhyanam. Only being Shiva Smarana will be of great help and blessings. Om Ata Shri Krishna Yajurvediya Shwethashwathara Upanishad Shri Adya Shankaracharya Kruta Mangalacharana Shlokam Om Nityanandam Niradharam Nikhiladharam Avyayam Nigamadhyagatam Nityam Neelakantham Namamyaham Om Atha Prathamodhyayah Shanti Mantrah Om Sahana Vavatu Sahanau Bhunaktu सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहैः ॐ शान्तिः शान्तिः शान्तिः. Friends, today being Mahashivaratri, we will do the Parayanama of the Shwethashwathara Upanishad, the first Adhyaya at least. Then we go for our study in continuation of yesterday. Let's do the Parayanam. Om Adashri Shwethashwatharopanishad Prathamodhyayah Harihi Om. Om Brahmavadino Vadanti Kim Karanam Brahma Kutasma Jataha Jivama Kena Kvaja Sampradishtaha Adhishtitaha Kena Suketareshu Vartamahe Brahmavido Vyavastham Kalasvabhavo Niyatir भूतानि योनिः पुरुष इति चिन्त्या संयोग येषां नत्वात्मभावात् आत्माप्यनीशः सुखदुःखहेतोः ते ध्यानयोगानुगता अवश्यन् देवात्मशक्तिं स्वगुणैर्निगूढां यः कारणानि निखिलानि तानि कालात्मयुक्तानि अतितिष्ठत्येकः तमेकनेमिं त्रिवृतं षोडशान्तं शतार्धारं विंशति प्रत्यराभिः अष्टकैः षड्भिर्विश्वरूपैकपाशं त्रिमार्गभेदं द्विनिमित्तैकमोहं पञ्चस्रोतोऽम्बुं पञ्चयोन्युग्रवक्त्रां पञ्चप्राणोर्मिं पञ्चबुद्ध्यादिमूलां पञ्चावर्तां पञ्चदुःखौघवेगां पञ्चाशद्भेदां पञ्चपर्वामधीमः सर्वा जीवे सर्वसंस्थे बृहन्ते अस्मिन् हंसो भ्राम्यते ब्रह्मचक्रे पृथगात्मानं प्रेरितारं च मत्वा जुष्टस्ततस्तेनामृतत्वमेति उद्गीतमेतत् परमं तु ब्रह्म तस्मिन् स्त्रयं सुप्रतिष्ठाक्षरं च अत्रान्तरं ब्रह्मविदो विदित्वा लीना ब्रह्मणि तत्पराः योनिमुक्ताः संयुक्तमेतत् क्षरमक्षरं च व्यक्ताव्यक्तं भरते विश्वमीशः अनीशश्चात्मा बध्यते भोक्तृभावात् ज्ञात्वा देवं मुच्यते सर्वपाशैः ज्ञाज्ञौ द्वावजावीशनीशौ अजाह्येका भोक्तृभोग्यार्थयुक्ता अनन्तश्चात्मा विश्वरूपो ह्यकर्ता त्रयं यदा विन्दते ब्रह्ममेततु क्षरं प्रधानममृताक्षरं हरः क्षरात्मना वीशते देव एकः तस्याभिध्यानात् योजनात् तत्त्वभावात् भूयश्चान्ते विश्वमाया निवृत्तिः ज्ञात्वा देवं सर्वपाशापहानिः क्षीणैः क्लेशैर्जन्ममृत्युप्रहाणिः तस्याभिध्यानात् तृतीयं देहभेदे विश्वैश्वर्यं केवलः आप्तकामः
एतज्ज्ञेयं नित्यमेवात्मसंस्थं नातः परं वेदितव्यं हि किञ्चित् भोक्ता भोग्यं प्रेरितारं च मत्वा सर्वं प्रोक्तं त्रिविधं ब्रह्ममेतत् वह्नेर्यथा योनिगतस्य मूर्तिः न दृश्यते नैव च लिङ्गनाशः स भूय एवेन्धनयोनि गृह्य तद्वोभयं वै प्रणवेन देहे स्वदेहमरणिं कृत्वा प्रणवं चोत्तरारणिं ध्याननिर्मतनाभ्यासात् देवं पश्येन्निगूढवत् तिलेषु तैलं दधिनीव सर्पिः आपस्रोतस्वर्णीषु चाग्निः एवमात्मात्मनि गृह्यते सौ सत्येनैनं तपसा योऽनुपश्यति सर्वव्यापिनमात्मानं क्षीरे सर्पिपरिवार्पितम् आत्मविद्या तपोमूलं तद्ब्रह्मोपनिषत्परम् इति प्रथमोऽध्यायः। ओम शांति शांति शांति। Friends, we are in this greatest effort of studying the Upanishad Shwethashwathara in the Sambandha Bhashyam. What a beautiful 3 topics are covered. Then umpteen number of quotes from various Upanishads Bhagavan Shri Adi Shankara is giving to drive to our hearts the point that only in the knowing of the self, the two through the study of the Upanishad, that we are able to get that Brahmapada, Atmapada, Mokshapada. There is no other way. Every other way of life is just continuous, constant binding alone. Okay. Krishna Vasudeva. Around 12 quotes we have seen. Tamevam viditva amrutah iha bhavati. 1. Nanya pantha vidyate ayanaya. 2. Nakchediha vedin mahati vinashtihi. 3. Ya etad viduhu amrutahate bhavanti. The 4th one.
Kimichan kasya kamaya sharira manusanjvaret. The fifth one. Tam viditva na lipyate karmana papakena. Sixth. Tarati shokam atmavit. The seventh one. Nichayatan mrityumukhat pramuchyate. The eighth one. Etadyo veda nihitam guhayam saha vidya granthim vikaritiha saumya. That was the ninth quote. Vidyate hridaya grantehe chidyante sarva samshayaha kshiyante chasya karmani tasmin drushte paravare. Tenth one. This we have studied very exhaustively. The 11th one, yesterday we saw, Yata Nadyah Sandamanaha Samudre Astangachanti Nama Rupe Vihaya Tata Vidvana Nama Rupad Vimuktaha Parat Param Purushamupaiti Divyam. This was from Katha Upanishad. This can be contemplated more and more for the clarity. So Yatha Nadyah Sandamanaha Samudre Astam Gachanti Namarupe Vihaya Tata Vidvan Namarupat Vimuktaha Parat Param Purusham Upaiti Divyam. A beautiful example of the river starting from the mountains or their srotas as they keep on flowing, and Samudre Chandamanaha Samudre. Sandamana also means slipping into what? Ultimately Samudra only. Then what happens to river? Astam Gachanti. All those rivers, n number of rivers entering into the ocean. What do you mean by the Astam Gachanti of the river? This is the most crucial thought. Nama Rupe Vihaya. Only the Nama Rupa of the river is gone. River never ceases to exist. It was always one with the ocean, but for the time being, taking up different Rupa Nama, it appeared to be different. So, what happened at that merger with the ocean is that river gave up its name and form. So, the subtle thought is what? The name and form only are the ones which made the river as if separate from the ocean. Otherwise, never ever the river is away from other than the ocean, because the source of the river is ocean itself. In the same way, Tatha Vidwan Namarupad Vimuktaha Parat Param Purusham Upaiti Divyam. In the same way, the sadhaka, by doing all the sadhana that is indicated in the Mundaka Upanishad, third Mundaka, second Khanda, Ashtamodhya, Ashtamashadhya, before that so many of sadhanas are done. When all of them are understood and done, he also, Tata Vidva, Nama Rupad Vimuktaha, Parat Param Purusham Upaiti Divyam. So all our Panchakoshas are nothing but the Rupa, and to that the Nama is given. This Rupa Natmaka Panchakosha, every part of it at any moment of time is nothing but the Parabrahman alone. So realizing that is the moksha. Parat Param Purusham Upaiti Divyam. So then at length we will not discuss now. Otherwise we have to take up the Bhashyam from that Mundaka Upanishad and talk to you. It was already done. So those details will not work out. But the example is to be kept in mind. In the same way, Tata Vidwan, the one who recognizes his essential self inside, Nama Rupa Vimuktaha. That Nama Rupa which was separating him from the Brahman, him from the other beings, him from the totality, that Nama Rupa he will no more carry the load of it. Nama Rupa Vimuktaha. The next line is very important. Parat Param Purusham Upaiti Divyam. So that Parat Para Purusha, Divya Purusha, Upaeti, he discovers his identity with that Purusha. Parat Para Purusha. Okay. Para means the Maya. Parat Para means even beyond the Maya, the Supreme Paramatma, whose nature is Divyam, the Dyotana. And Purusha means Purishayana, the Purnatvat, all those definitions. So this was the 11th quote we have exhaustively seen. Then the 12th also we studied yesterday, where
It is said, Sayoha vai tat paramam brahma veda brahmaiva bhavati. The third Mundakam, second adhyaya, the very next shloka above after the above one, Parat Param Purushamai Vaidi Divyam. Then the next quote is Sayoha vai tat paramam brahma veda brahmaiva bhavati. Saha yaha vai paramam brahma veda. The one whoever is through the sadhana indicated discovers that Parabrahman, Brahma eva bhavati. He becomes one with Brahman. इसके बाद ही नास्य कुले अब्रह्मविद् भवति तरति शोकम तरति पापमानम गुहा ग्रंथिभ्यो विमुक्तो अमृतो भवति एवं वेदा. This is how that Upanishad puts there. But here the quote selected by Shankara is Sayo havai tat paramam brahma veda brahma eva bhavati. So there are two things. Only by being Brahman that there is freedom from all limitations. And to be the Brahman, we have to be Veda. Only know Brahman because we are already there. And already that Brahman is discovered in the cave of our own heart through meditation. Therefore, what is spiritual sadhana in short? Bringing our all attention from everywhere else into the heart. And attentively we focus on that self, the substratum, which is beyond all the panchakoshas or the three dehas, and then recognize that as our essential self, and that self is there as the self in all beings. So in me I have discovered the self and substratum. In everyone I discovered the self and substratum. That self and substratum in this or that, everywhere it is one without second, and that is me. That experience is called as Brahma Prapti, Moksha Prapti. Now any sacrifice, any effort done for the achieving this is worthy and must be done unhesitatingly. So till this conviction happens, or for this conviction to happen, again the only thing is keep on listening and studying to Upanishads only from our gurus and acharyas. Minus that, anything else from anybody we listen, we get tempted, we get the desire, we try to get it, for that we do the things. By the result of the things done, definitely the desired thing will come, but it is not the moksha, it is not the eternality, it is not the bliss in finitude, it is only again the perishable gain. Having gained it, it goes away. Again, we are back to the zero level of square one. But when Brahman is gained, the two things are: one, it is infinite, eternal, blissful. Second is what? It never goes away again. So, see how far this sentence heard now is entering into our hearts. Are we listening only with the ears, Shravanendriya? Are we listening with the mind, the manana Shravanendriya, that there is some sentiment feeling? Or are we listening with Buddhi Indriya, that we are analyzing, understanding, accepting, then convinced and committed and pursuing only this sadhana of Brahma Prapti? That is the idea behind Bhagavan Shankara giving all these quotes for us to study. Isn't it? In the heat of these convictions, slowly one by one, the unwanted involvements in the world have to be reduced. And we should pray also to Lord Shiva, Mahashivaratri today, like yesterday we saw. However, Bhagavan Adishankara was praying Upeksha no chet kim naharasi bhavadhyana vimukam durasha bhuishta mama hridayamaho. O Lord, why are you doing the upeksha? Bhavadhyana vimukata I have, let me become sanmukha to your dhyana. And durasha bhuishtata is there in me, remove all that. So praying to the God, studying the Upanishads, getting guidance from the Guru, using our own intellect, making a strict discipline and sticking to that. These are the 5-6 ways by which we take a U-turn from
going into the world and worldliness to come to the source, the Brahman, the Atman, the self in our own self. There is no greater Vidya than this. There is no greater Jnana than this. There is no greater conviction than this. There is no greater pursuit than this. Then every sadhana that is required to be done to achieve this is worthy. And anything which is contradictory to this takes us away from the Brahman. We have to guard ourselves from that. Even after listening so many times, now you see, still the vasana, still our outwardness, still our ashraddha in the tattva, in the shastra, in the guru who is teaching us. How many diseases we have? Mental, intellectual, vasana level diseases. That's why the relentlessness. That's why the prarthana to us. In the relentlessness, it is our effort. Through the prarthana, it is His grace. Both together slowly mold us towards this path. So, saha yaha vai paramam brahmaveda brahma eva bhavati. So, the knower of Brahman becomes Brahman. Becoming Brahman alone is the moksha from becoming the jiva, etc. So, here becoming is never that I was not Brahman, that I am now becoming. I am already that. It's only knowing it, realizing it. So, feeling that uh, beautiful thought while praying to Lord Shiva and Guru Parampara and Shruti Mata. Ki, may I pursue only Brahma Prapti. Nothing else should be my goal. In that way, let us chant this one for 12 times. Sayo havai tat paramam brahma veda brahmaiva bhavati. Sayo havai tat paramam brahma veda brahmaiva bhavati. Sayo havai tat paramam brahma veda brahmaiva bhavati. Sayo havai tat paramam brahma veda ब्रह्मैव भवति स यो ह वै तत्परमं ब्रह्मवेद ब्रह्मैव भवति स यो ह वै तत्परमं ब्रह्मवेद ब्रह्मैव भवति. While chanting this, any vritti, any sankalpa, any vasana, any actions which are abrahma, which are opposite to Brahma Prapti, feel disinterested in them. Request to all those vastus also, devatas also, to save us, to leave us, so that we pursue only the Brahma Tattva. So all this deeply should happen. सयो हवै तत्परमं ब्रह्मवेद ब्रह्मैव भवते सयो हवै तत्परमं ब्रह्मवेद ब्रह्मैव भवति सयो हवै तत्परमं ब्रह्मवेद ब्रह्मैव भवते सयो हवै तत्परमं ब्रह्मवेद ब्रह्मैव भवति सयो हवै तत्परमं ब्रह्मवेद ब्रह्मैव भवति सयो हवै तत्परमं ब्रह्मवेद Brahmaiva bhavati. Dozen quotes are done. Now the 13th one. What is that? Same. Sayo havai tad achayam ashariram aloitam shukbram aksharam vedayate yastu somya. The Prashna Upanishad, fourth Prashna, the Shaibhya Satya. Kaushalyascha Ashwalayana, what he asked, in that question's answer, the Pipalada Rishi tells this one. What is it? Sayo Havai, Sahaya Havai. The one, whoever he may be, who indeed, Tat, that Paramatma, which is Achayam, which is Ashariram, which is Alohitam, which is Shubhram, which is Aksharam, Vedayate. He knows. Yahatu, whoever he may be. Oh Saumya, oh so Kaushalya Shashalainaha, and all of you. Sa Sarvavit Bhavati, Sarvagnya Bhavati. That is the completion of that shloka there. Sa Sarvagnya Bhavati, Sarvaha and Gnahacha Bhavati. After that, there is nothing other than him for creating samsara. Otherness से samsara होता है. When through Vedanta we discover that one principle everywhere, there is no samsara. There may be vyavahara as time pass, but there is no samsara. So, saha yahavai tat achayam. Achaya means chaya rahitya. Chaya is reflection. The reflection is this pure consciousness reflected in the aham vritti. Therefore, achayam means jiva bhava rahityam.
Jiva Bhava Rahityam. Therefore, Ashariram. To this Jiva only are the three Shariras, the Stula, Sukshma and Karan. So, Ashariram. Then the third one is Alohitam. Alohita means there is no Lohitam, Rajoguna in him. Because only when there is Sharira, there is Kamagunadi, Rajogunas are there. Because of that, Shubhram. Shubhram is Shuddham. Is Shuddha Sattva Guna also? Shubhram. Shuddha Tattva. Beyond even Sattva Guna. Shuddha Sattva. So Shubhram, therefore Aksharam. That imperishable. Aksharam, imperishable. It always is there as it is. So by saying Shubhram, the Dvaita is rejected. By saying Alohitam, Rajoguna and disturbance and desires and desire prompted activities are rejected. By saying Ashariram, all the three dehas are rejected. Achayam, by that the Jiva Bhava is rejected. No, these are all the things to be noted, kept, and then we have to go into that secluded place of some sadhana sthala, and there we have to contemplate on these things and go deep into meditation. Pray for that when it is not possible right now in this life because of outer world or our own inner personality. And ourselves also, as we saw 4 days back in our morning introductory class, along with grace, we also have to consciously, with our Purushartha ability, should do these things only. In small little doses. Make your house only as an ashrama. Commit for the 5 days of sadhana. Tell everybody, don't disturb. I'll come only once for the food or twice for the food. That's it. Or go somewhere ashram and do only this अध्ययनम ध्यानम. So ये करने से हमको where do we stand वो भी पता चलेगा. Our prayer to God also will be heard by Him because seeing we are sincere. He is seeing we are trying. And then this way, these Upanishadic truth, the Brahman is realized. Let us chant this one 12 times. Narayana. Sayo havai tadachayam ashariram alohitam shubhram aksharam vedayate yastu somya. Remember, this sentence by itself quoted is incomplete. Saha sarvavit sarvagnya bhavati. You have to add it. Again, Sayo Havai Tadachayam Ashariram Alohitam Shubhram Aksharam Vedayate Yastu Saumyam. Sayo Havai Tadachayam Ashariram Alohitam Shubhram Aksharam Vedayate Yastu Saumyam. Sayo Havai Tadachayam Ashariram Alohitam Shubhram Aksharam Vedayate Yastu Saumyam. Sayo havai tadachayam shariram alohitam shubhram aksharam vedayate yastu saumya. Sayo havai tadachayam shariram alohitam shubhram aksharam vedayate yastu saumya. Sayo havai tadachayam shariram alohitam shubhram aksharam vedayate yastu saumya. Sayo havai tadachayam ashariram alohitam shubhram aksharam vedayate yastu somya. Sayo havai tadachayam ashariram alohitam shubhram aksharam vedayate yastu somya. Sayo havai tadachayam ashariram alohitam shubhram aksharam vedayate yastu somya. Sayo havai tadachayam ashariram alohitam Shubhram Aksharam Vedayate Yastu Somya. Sayo Havai Tadachayam Ashariram Alohitam Shubhram Aksharam Vedayate Yastu Somya. See, when we repeatedly do, you can remember the mantra also. And in this mood of studying Upanishads, contemplating on them, meditating on them, only we have to be to recognize the truth is a necessary condition and nothing bad, nothing wrong in it. And we have to do it. Lots of sacrifice, etc., are required for it. Now, one more thing in this mantra, you see, first few words. What have they done? They have done the rejection of the anatma. That is what always the first sadhana in Vedanta of the Nishedhatmaka sadhana.
निषेध, व्यतिरेक कहते हैं उसको. Then comes the Anvaya, Videyatmaka Sadhana. In that Aksharam, one word alone used. Ashubhram and Aksharam. All other are Nishedhatmaka. Achayam, Ashariram, Alohitam. These three are Nishedhatmaka. Then Shubhram as well as the Aksharam are Videyatmaka. So, in the highest level of sadhana, rejection of the not self has to be so much done because the vasanas of it are so many in us. The habits to live life at the anatma level, taking it as an atma, has been continued from many lives, including this life. So, for all that to go away, we have to do the Vyatireka sadhana a lot. Then only we'll be able to sit on the seat of meditation and can be effectively do the Anvaya sadhana. Otherwise, the mind will be distracted only to the Anatma again and again. So, Sayo Havaidadachayam Ashariram Alohitam Shubhram Aksharam Vedayate Yastu Somya. 12 quotes ho gaye. 13, sorry. Now, the 14th one is Sasarvamavaiti tam vedyam purusham veda yatha mavo mrityuh parivyathaha. That is what Sasarvamavaiti is the continuation of above mantra. He will be knowing everything. Then tam vedyam purusham veda yatha. That Purusha who is worthy of knowing, when one knows, so Mita Mavo Murtyu Parivyataha. So may you discover that Amruta Purusha so that the Vyatha Parivyata regarding Mrityu never touches you. In that way, that Pippala the Rishi places all these 6 students who have assembled there, stayed for 1 year, created tapasya, did tapasya, shraddha and all brahmacharya, then pleased the Guru to that disciples. Guru having given them chance when they ask question while answering them, he has given this blessing. So, Yatha mavo mrityur vyatha. May you realize the self so that your vyatha for the mrityu is no more there. So this has got so many things to discuss. We will do this 14th mantra adhyanam tomorrow. So spend the whole day in Shiva Smarana, Brahma Smarana. Om, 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 Om. Om Purnamadaha Purnamidam Purnat Purnamudachyate Purnasya Purnamaadaya Purnamevavashishyate. Om Shanti Shanti Shanti. Hari Om. Shri Gurubhyo Parameshibhyo Parabrahmane Sati Matre Tatsat Brahmarpanamastu. Shivaratri wishes, prayers for all. For 1 week, class will be at this time, 7 a.m. Friends, do join in 2 minutes for Yoga Darshana class.